ॐ ज्ञानिनामपि चेतांसि देवी भगवती सा बलादाकृष्य मोहाय महामाया प्रयच्छति। दुर्गे स्मृता हरसि पितुमे शेष जन्तोः स्वस्थैः स्मृता मतिमतिव शुभां ददासि। दारिद्र्य दुःखभयहारिणी कात्वधन्या सर्वोपकारकरणाय सदार्धचित्ता। सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु। शरणागत दीनार्त परित्राणपरायणे सर्वस्यार्तिहरे देवी नारायणी नमोऽस्तु। सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयभयस्त्राहीनो देवी दुर्गे देवी नमोऽस्तु। रोगान् शेषान् अपहंसि तुष्टा रुष्टा तु कामान् सकलान् अभीष्टान्। त्वामाश्रितानां न विपन्नराणां त्वामाश्रितया श्रेतां प्रयान्ति। सर्वा बाधा प्रशमनं त्रिलोकस्याखिलेश्वरी एवमेव त्वया कार्यम् अस्मद्वैरिविनाशनम्।